नमो भगवते वासुदेवाय। नारायणीयं दशकं 44। गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिस्त्वद्गृहं विभो गतवान्। नन्दोऽथ नन्दितात्मा वृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकधीः। यदुवंशाचार्यत्वात् सुनिभृतमिदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि। कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नामरहसि विभो। कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदघकर्षित्वं वा कथयदृशिः कृष्णनाम ते व्यतनोत्। अन्यांश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्त्वामप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः। द्रुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वमृषिवर्यः। जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदम्। श्रोष्यति सुविमलकीर्तिः अस्येति भवद्विभूतिमृषिरूचे। अमुनैव सर्वदुर्गम् तरितास्थकृतास्थमत्र तिष्ठध्वम् हरिरेवेत्यनभिलपन् इत्यादि त्वामवर्णयत् स मुनिः। गर्गेऽथ निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश। नारायणाखिलगुरो भगवन्नमस्ते। ॐ श्री हरये नमः। ॐ श्री हरये नमः। ॐ श्री हरये नमः। गुरुवायूरप्पा शरणं। Please like, share and subscribe for more videos from Agre Pashyami channel. Follow us on Instagram, link in description.